नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। नमो नवघनश्याम काम कामितदेहिने कमलाकाम सौदाम कणकामुक गेहिने। पक्षतावच्छेदक विशेषणानां प्रसक्तिः स्वरूपम् इत्येतत् सर्वं विचार्यमाणमस्ति। तत्र ब्रह्मप्रमा अतिरिक्त अबाध्यत्वम् इति विशेषणं शुक्तिरूप्यस्य प्रातिभासिकस्य पक्षबहिर्भावसिद्ध्यर्थं निवेशितम् इति तु निरूपितम्। तदनिवेशे सिद्धसाधनं भवति। सिद्धसाधनं कस्मिन् मते इति तु विशिष्य वक्तव्यम् इति भट्टभास्करमतानुसारेण तत् सिद्धसाधनस्य उपपत्तिर्वक्तव्या इति च अन्ततो गत्वा ब्रह्मानन्दीये निरूपितम्। इदानीं यदा कश्चित् प्रतिवादी प्रतिपक्षे भवति तदनुसारेण किञ्चित् विशेषणम्, अन्यः प्रतिवादी प्रतिपक्षे भवति तदनुसारेण अन्यद् विशेषणम् इत्येवं यदि भवता उच्यते, यदा सर्वे प्रतिवादिनः नैयायिकाः माध्वाः भट्टभास्करादयः इत्येवं रीत्या भिन्न भिन्न मत अनुयायिनः अद्वैत प्रतिपक्षिणः यदा भवन्ति तर्हि कथम् इति शंका भवति। तत्र उक्तं न युगपत् सर्वैः सह विप्रतिपत्तिः। युगपत् सर्वैः सह विप्रतिपत्तिरेव नास्ति। अनेकैः सह एकस्य युद्धम् इति नास्ति, एकैकेन सह युद्धं। तस्मात् सर्ववादिनां यथा आनुकूल्यं स्यात् तथा किञ्चित् वक्तव्यम् इति नास्ति इत्येव, अन्यथा विचारो न प्रवर्तयितुं शक्यते। अतः यः प्रतिपक्षे अस्ति तदनुसारेण विप्रतिपत्तिः इत्येव, तदनुसारेणैव विशेषणं निर्देष्टव्यं, पक्षतावच्छेदक साध्यादिकं निर्देष्टव्यम् इत्येव। इदं पक्षतावच्छेदकविषये इत्येव न, साध्यविषयेपि तथैव। साध्यं प्रतिपक्षिणां मतम् अनुसृत्य निर्देष्टव्यमस्ति। इदानीं तदुपरि शंका क्रियते। तुच्छे बाधवारणाय सत्वेन प्रतीत्यर्हत्वम् इति विशेषणं दत्तं। सत्वेन प्रतीत्यर्हत्वं नाम सत्वप्रकारक प्रतीति विषयत्व योग्यत्वम् इत्यस्ति। एतं निवेशे सत्यपि तुच्छे बाधवारणं न संभवति इति शंका। यतः सत्वेन प्रतीति योग्यत्वम् अन्ततो गत्वा योग्यतावच्छेदकं किमिति वक्तव्यं। तदा सत्तादात्म्यं योग्यतावच्छेदकम्। सत्तादात्म्यं शशशृङ्गादौ नास्ति।
अतः तस्य वारणं भवति इति खलु भवताम् आशयः, परन्तु तथा न। सत्तादात्म्यं शशशृङ्गादौ कुतो न भवति इति कश्चित् आशङ्कां करोति। यतोहि सत्तादात्म्यं घटादौ व्यावहारिकं सत्तादात्म्यम् अस्ति, शुक्तिरूप्यादौ प्रातीतिकं सत्तादात्म्यम् अस्ति इति खलु भवतां व्यवस्था। इदं प्रातीतिकं सत्तादात्म्यं तुच्छेपि कुतो न स्यात् इति। तुच्छेपि प्रातीतिकं सत्तादात्म्यं भवतु, तथा च प्रातीतिकसत्तादात्म्यस्य तुच्छेपि सत्त्वात् तस्य पक्षबहिर्भावो न भवति। सत्त्वेन प्रतीत्यर्हत्वयोग्यत्वं नाम सत्तादात्म्यम् इति पर्यवसितम्। तच्च व्यावहारिकं वा प्रातिभासिकं वा इति भवता विशेषो नोक्तः। तर्हि प्रातीतिकस्य सत्तादात्म्यस्य तुच्छेपि सम्भवात् सत्तादात्म्यं तत्र अस्ति, अतः तुच्छस्य पक्षबहिर्भावो न सिद्ध्यति इति आशंका। यद्यपि तुच्छस्य अध्यासो नास्ति, तथापि तुच्छे सत्तादात्म्यं प्रतीयते। सदिति भ्रान्तिनिर्वाहाय सत्तादात्म्यं प्रतीयते इति वक्तव्यं। तच्च प्रातिभासिकं संभवति तस्य कल्पने बाधकाभावात् इति शंका। अस्तु, तर्हि व्यावहारिकं सत्तादात्म्यं निवेशयामः। तुच्छे प्रातीतिकं सत्तादात्म्यं किल अस्ति अन्ततो गत्वा, वयं तु व्यावहारिकं सत्तादात्म्यं निवेशयामः। व्यावहारिकं सत्तादात्म्यं तुच्छे नास्ति, तस्मात् तस्य वारणं भवति इति यदि उच्यते तर्हि प्रथमं विशेषणं व्यर्थं स्यात्। प्रातिभासिकस्य पदार्थस्य पक्षबहिर्भावाय खलु प्रथमं विशेषणं दत्तं ब्रह्मप्रमा अतिरिक्ताबाध्यत्वमिति। तदिदानीं नावश्यकं, यतोहि प्रातिभासिकेषु पदार्थेषु व्यावहारिकं सत्तादात्म्यं नास्ति। भवता च सत्तादात्म्यं व्यावहारिकं निवेश्यते, तर्हि द्वितीयेन दलेनैव शुक्तिरूप्यस्यापि पक्षबहिर्भावः सिद्ध्यति इति स्थिते प्रातिभासिकस्य शुक्तिरूप्यादेः पक्षबहिर्भावाय प्रथमं विशेषणं यत् निवेशितं तत् व्यर्थं स्यात्। अस्तु, व्यर्थमेव, तत् त्यज्यताम्। प्रथमं विशेषणं त्यज्यताम् इत्युक्ते ग्रन्थविरोधः। ग्रन्थकारैस्तु किमुक्तं? मूलग्रन्थविरोधो भवति। ग्रन्थकारैस्तु शुक्तिरूप्यादेः पक्षबहिर्भावाय सिद्धसाधनवारणाय प्रथमं विशेषणम् इत्युक्तं न वा? तर्हि मूलकारस्य कः अभिप्रायः स्यात् इति। तस्मात् ग्रन्थविरोधो भवति। एवञ्च ग्रन्थश्च सङ्गमनीयः, प्रथमविशेषणस्य सार्थक्यं च वक्तव्यम् इत्येवं स्थिते तत्र उच्यते। समाधानं, व्यावहारिकसत्तादात्म्यं वयं न निवेशयामः। एतावता तर्हि तुच्छेपि तुच्छस्य पक्षबहिर्भावो न स्यात्, यतोहि तुच्छेपि प्रातिभासिकं सत्तादात्म्यम् अस्ति किल इति चेत् न। तुच्छे प्रातिभासिकमपि सत्तादात्म्यं नास्ति एव इति समाधानं। यतोहि प्रातिभासिकं सत्तादात्म्यं कुत्र भवति इति चिन्तनीयम्। इदं च तादात्म्यम् उत्पद्यते, अविद्यया उत्पद्यमानं तादात्म्यम् इदम्। अविद्यया यदा रजतम् उत्पद्यते अधिष्ठानगतया अविद्यया, शुक्त्यवच्छिन्नचैतन्यगता गतया अविद्यया यदा रजतम् उत्पद्यते इत्युक्ते सा अविद्या यदा रजताकारेण परिणमते तदानीमेव तादात्म्याकारेण परिणमते। प्रथमतः रजताकारेण परिणामः, अनन्तरं रजततादात्म्याकारेण परिणामः इत्यादिकं नास्ति। रजताकारेण यदा परिणामः तदा एव रजततादात्म्याकारेणापि परिणामः इति प्रातिभासिकस्थले स्थितिः। अनेन किम् आयातम् इत्युक्ते कश्चन नियमः कल्प्यते। यदा रजता तादात्म्याकारेण परिणामः वक्तव्यः तदा रजताकारेण परिणामोऽपि वक्तव्यः।
रजताकारेण परिणामं विना रजततादात्म्याकारेण परिणामो नैव वक्तुं शक्यते इति। अनयोः परिणामः समकालः इति कृत्वा रजताकारेण परिणामं विना रजतगतसत्तादात्म्याकारेण परिणामः अविद्यायाः न भवति इति तत्र नियमः कल्पितः। अनेन नियमेन प्रकृते कः उपयोगः इत्युक्ते तुच्छे शशशृङ्गादौ सत्तादात्म्याकारेण अविद्यायाः परिणामो न कल्पयितुं शक्यते। किमर्थम् इति चेत् तुच्छाकारेण परिणामं विना तुच्छगत सत्तादात्म्याकारेण परिणामो न भवति। काचन अविद्या परिणमते इति खलु वक्तव्यम्। अनिर्वचनीयं सत्तादात्म्यम् उत्पद्यते इति वक्तुं यथा शुक्तिरूप्ये अनिर्वचनीयं सत्तादात्म्यम् उत्पद्यते इति वक्तव्यं, तर्हि सत्तादात्म्याकारेण काचन अविद्या परिणमते इति वक्तव्यम्। उच्यताम् इत्युक्ते न शक्यते वक्तुं, यतोहि यद्गतं सत्तादात्म्यं प्रतीयते तदाकारेण परिणामं विना सत्तादात्म्याकारेण परिणामो न भवति। तथा च शशविषाणे सत्तादात्म्याकारेण अविद्यायाः परिणामो वक्तव्यश्चेत् शशविषाणाकारेण परिणामो वक्तव्यः इति, तच्च वक्तुं न शक्यते। शशविषाणे सत्तादात्म्याकारेण अविद्यायाः परिणामो वक्तव्यश्चेत् शशविषाणाकारेणापि परिणामो वक्तव्यः। उच्यताम् इत्युक्ते शशविषाणस्यापि प्रातिभासिकत्वमेव आयाति। शशविषाणम् अस्ति इति कस्यचित् स्वारसिको भ्रमः यदि वर्तते तर्हि इष्यते एव तत्। तस्यां दशायां भ्रान्तिविषयीभूतस्य शशविषाणस्य असत्वमेव नास्ति। यतः असत्वं नाम किं? सत्त्वेन प्रतीति अनर्हत्वं खलु। यत् शशविषाणं कस्यचित् सत्त्वेन प्रतीयते, यतोहि सम्भाव्यते वञ्चकवाक्यं श्रुत्वा प्रतारकवाक्यं श्रुत्वा शशस्यापि विषाणमस्ति इति कश्चित् प्रतारकः वदति। तदीयं वाक्यं श्रुत्वा क्वचित् गतः किमपि पश्यन् इदमेव शशविषाणम् इति मन्यते इति चिन्त्यताम्। तत्र तदीयभ्रान्तिविषयीभूतं शशविषाणं तुच्छं न, किन्तु प्रातिभासिकमेव। तत्र सत्तादात्म्योत्पत्तिः इष्यते। तादृश प्रातिभासिकस्य शशविषाणस्यापि उत्पत्तिः इष्यते। इदमन्यत्। इदम् अस्माभिः तुच्छम् इति शब्देन उच्यमानं शशविषाणम् अथवा किम् एतत् सर्वं किम् अखण्डं शशविषाणत्वं। शशविषाणत्वम् इति कश्चित् अखण्डो धर्मः, तत्र प्रातिभासिकं न शशविषाणम्। अतः शशविषाणाकारेण अविद्यायाः परिणामो न भवति इति कृत्वा तत्र सत्तादात्म्य आकारेणापि परिणामो न भवति। तस्मात् शशविषाणे सत्तादात्म्यं नास्त्येव। अतः सत्तादात्म्यम् इत्यस्मिन् अर्थे पर्यवसितेन द्वितीयविशेषणेन तुच्छस्य पक्षबहिर्भावः सम्भवत्येव इति तावन्मात्रमस्तु। इदानीम् अन्या आशंका, ब्रह्मणः पक्षबहिर्भावाय तृतीयं विशेषणं यद्दत्तं तन्नावश्यकम् इति शंका। सत्तादात्म्यम् इति विशेषणेनैव ब्रह्मणोपि वारणं कर्तुं शक्यते। ब्रह्मप्रमा अतिरिक्त अबाध्यत्वं ब्रह्मण्यस्ति। सत्त्वेन प्रतीत्यर्हत्वं च ब्रह्मण्यस्ति इति कृत्वा ब्रह्मणोपि पक्षे अन्तर्भावः स्यात्, पक्षे प्रवेशः स्यात्। अन्तर्भावो नाम पक्षे प्रवेशः स्यात् इति भिया खलु ब्रह्मप्रमातिरिक्ताबाध्यत्वे सति सत्त्वेन प्रतीत्यर्हत्वे सति चिद्भिन्नत्वम् इति चिद्भिन्नत्वरूपं तृतीयं विशेषणं चितः ब्रह्मणः पक्षबहिर्भावाय निवेशितं, नो चेत् बाधो भवति इति भवता उक्तम्। इदानीम् उच्यते तन्नावश्यकम्, यतोहि द्वितीयं दलं ब्रह्मणोऽपि वारकमस्ति। द्वितीयं दलं किम् अस्ति? सत्त्वेन प्रतीत्यर्हत्वम् इति। सत्त्वेन प्रतीत्यर्हत्वं ब्रह्मणोऽपि अस्ति किल इति भवता प्रष्टुं शक्यते। सत्यं, तस्य आपाततः अर्थस्वीकारे ब्रह्मणः अपि सत्त्वेन प्रतीत्यर्हत्वम् अस्ति इति वक्तुं शक्यते।
परन्तु इदानीं परिष्कारः कृतः। किं नाम सत्त्वेन प्रतीतिर्हत्वं सत्तादात्म्यम् इति परिष्कृतं। यदा सत्तादात्म्यम् इत्युक्ते सत्प्रतियोगिकतादात्म्यं तत्र सत्तादात्म्यम् इत्यस्य कोऽर्थः सतः तादात्म्यं। सतः तादात्म्यं सद्रूपे ब्रह्मणि भवति वा? न भवति। किमर्थं? तादात्म्यं नाम भेदाभेदः। तर्हि सत्पदार्थस्य तादात्म्यं ब्रह्मणि कथं भवति? तस्य सद्रूपत्वात्। तादात्म्यम् इति कथनेनैव भेदघटितः अभेदः आगतः। एवञ्च ब्रह्मणः सदभिन्नत्वात् अत्यन्ताभिन्नत्वात् सद्रूपत्वात् सत्तादात्म्यं नास्ति। एवञ्च सत्त्वेन प्रतीयमानत्वम् इति शब्दस्य यथाश्रुतार्थग्रहणे एव ब्रह्मणि तदस्ति, यतः तद्वारणाय चिद्भिन्नत्वं निवेशनीयम् इति स्थितिः। इदानीं तथा नास्ति। सत्प्रतियोगिकत्वविशिष्टतादात्म्यम् इति यदा निवेश्यते, सत्प्रतियोगिकत्वविशिष्टं तादात्म्यं ब्रह्मणि नास्त्येव। तथा च ब्रह्मणः पक्षे प्रवेशो नास्ति। तथा च ब्रह्मणि वारणाय ब्रह्मणि पक्षे प्रवेशवारणाय दलं निवेशनीयं, चिद्भिन्नत्वं निवेशनीयम् इति न वक्तव्यं खलु इति शङ्का। तत्र समाधानं सत्यम् इति अङ्गीकर्तव्यम्। एकं सत्प्रतियोगिकत्वविशिष्टतादात्म्यम् इत्यर्थे यदि पर्यवसानं क्रियते तर्हि नापेक्षते एव ब्रह्मणः पक्षबहिर्भावाय चिद्भिन्नत्वम् इति दलं नावश्यकम्। अस्तु, तर्हि तथैव अस्तु इत्युक्ते तथा न। ग्रन्थकारस्य पङ्क्तिविरोधो भवति। ग्रन्थकारस्तु तुच्छ ब्रह्मणो वारणाय बाधवारणाय चिद्भिन्नत्वं निवेशनीयम् इत्युक्तवान्। तेषां तर्हि कः आशयः स्यात् इति चेत् तेषाम् अयम् आशयः सत्प्रतियोगिकत्वविशिष्टतादात्म्यम् इति निवेशनं मास्तु, सत्प्रतियोगिकत्व उपलक्षिततादात्म्यम् इति निवेश्यते। तावतापि तुच्छस्य वारणं कर्तुं शक्यते। द्वितीयं दलं तुच्छस्य वारणाय प्रवेशनीयमस्ति। तुच्छस्य वारणाय द्वितीयं दलं यदा प्रवेशनीयं तत् सत्प्रतियोगिकत्वविशिष्टतादात्म्यम् इत्येव निवेशनीयमिति नास्ति। सत्प्रतियोगिकत्व उपलक्षिततादात्म्यनिवेशनेनापि तुच्छस्य वारणं कर्तुं शक्यते। यतोहि तुच्छे सत्प्रतियोगिकत्वविशिष्टतादात्म्यमपि नास्ति, उपलक्षिततादात्म्यमपि नास्ति। अतः सत्तादात्म्यं सत्प्रतियोगिकत्व उपलक्षिततादात्म्यमेव निवेशितम् इति यदा स्वीकुर्मः तदा तद् ब्रह्मण्यपि भवति। तस्मिन् पक्षे ब्रह्मणः पक्षे प्रवेशः स्यात्। तद्वारणाय तृतीयं विशेषणम् आवश्यकम् इत्यभिप्रायेण ग्रन्थकारः ब्रह्मणि बाधवारणाय चिद्भिन्नत्वनिवेशः कर्तव्यः इत्युक्तवान् इति। इदानीम् अन्या शङ्का। सत्तादात्म्यम् इति द्वितीयं विशेषणम् अस्ति। तदादाय एव पुनः शङ्का। सत्तादात्म्यं सत्तादात्म्ये अस्ति वा? सत्तादात्म्यं सत्तादात्म्ये अस्ति वा? अस्ति चेत् आत्माश्रयः, नास्ति चेत् सत्तादात्म्यस्य मिथ्यात्वं न साधयितुं शक्यते। सत्तादात्म्यं ब्रह्म न, असदपि न। तर्हि सत्तादात्म्यम् इति योऽयं पदार्थः तस्य मिथ्यात्वं साधनीयं ब्रह्मभिन्नत्वात्। तर्हि सत्तादात्म्यस्य पक्षे अन्तर्भावः कर्तव्यः, पक्षे प्रवेशः कर्तव्यः, अन्यथा तत्र मिथ्यात्वं न सिद्ध्येत्। पक्षतावच्छेदकविशेषणानि यानि भवन्ति तानि पक्षे विद्यमानेषु सर्वेषु पदार्थेषु अपेक्षन्ते खलु। तर्हि सत्तादात्म्यस्यापि पक्षे निवेशनम् आवश्यकं। पक्षे पक्षान्तर्गते च सत्तादात्म्यं नास्ति, द्वितीयं दलं नास्ति। ब्रह्मप्रमातिरिक्त अबाध्यत्वम् अस्ति, चिद्भिन्नत्वम् अस्ति, परन्तु सत्तादात्म्यं नास्ति,
सत्तादात्म्ये सत्तादात्म्यं नास्ति। तथा च द्वितीयविशेषणस्य तत्र असमन्वयादेव सत्तादात्म्यस्य पक्षे प्रवेशो न स्यात्। तथा च तत्र मिथ्यात्वं न सिद्ध्येत् इति शङ्का। तस्य समाधानम् उक्तं। तत्र आत्माश्रयो न गण्यते, स्वस्यैव स्वस्मिन् वृत्ति स्वीक्रियते इति। सत्तादात्म्यस्य सत्तादात्म्ये स्वस्यैव स्वस्मिन् स्वरूपसम्बन्धेन वृत्ति स्वीक्रियते इति एकं मतम् उक्तं। यथा घटाभावे घटो नास्ति इति प्रतीत्या भूतले विद्यमानो यः घटाभावः, घटाभावे विद्यमानः यः घटाभावः, सः अधिकरणीभूत घटाभावस्वरूपः इत्युच्यते। घटाभावे घटः अस्ति वा नास्ति, तर्हि घटाभावे घटाभावः अस्ति इति आयातम्। घटाभावे विद्यमानो यः घटाभावः, सः अधिकरणीभूत घटाभावस्वरूपः, नो चेत् अनवस्था भविष्यति। यतोहि घटाभावे घटाभावः, तत्र घटोऽस्ति वा नास्ति, तर्हि तत्र पुनः अन्यः घटाभावः इत्येवम् अनवस्था भिया। घटाभावद्वयं तत्र नाङ्गीक्रियते यथा, तथा सत्तादात्म्ये सत्तादात्म्यान्तरम् इति कल्पनं न क्रियते, किन्तु सत्तादात्म्ये यत् सत्तादात्म्यं तत् आश्रयीभूत सत्तादात्म्यस्वरूपम् इति स्वीक्रियते। तस्मात् सत्तादात्म्येपि स्वम् अस्ति, स्वस्मिन् स्वम् अस्ति इति एवम् एकं कल्पनं कृत्वा सत्तादात्म्यस्य पक्षे प्रवेशः सम्पादयितुं शक्यते इति एकं समाधानम्। अथवा किं कर्तव्यं, सत्तादात्म्यत्व अन्यतरवत्वम् इति कर्तव्यं। किमस्ति, सत्तादात्म्यत्व अन्यतरवत्वम् इति कर्तव्यं। तेन किं जातम् इत्युक्ते, सत्तादात्म्ये सत्तादात्म्यत्वम् अस्ति, सत्तादात्म्यत्वे सत्तादात्म्यम् अस्ति, सत्तादात्म्ये सत्तादात्म्यत्वम् अस्ति, सत्तादात्म्यत्वे सत्तादात्म्यम् अस्ति। एवञ्च सत्त्वेन प्रतीयमानत्वं नाम सत्तादात्म्यत्व अन्यतरवत्वम् इत्येवं यदि परिष्क्रियते तर्हि तस्यापि तत्र योजनं कर्तुं शक्यते इत्येवम् एतावता पक्षतावच्छेदक घटक विशेषणानां तात्पर्यं सार्थक्यं निरूपितम्। अन्येपि केचन अंशाः ब्रह्मानन्दीय अधिकाः वर्तन्ते, ते नोक्ताः, मुख्याः अंशाः उक्ताः। अनन्तरम् इतरविशेषणद्वयं तु बाधवारणाय तुच्छे ब्रह्मणि च बाधवारणाय आदरणीयमेव तत्र उक्तं खलु। तत्र अन्या एका अधिका शङ्का क्रियते। तुच्छे ब्रह्मणि च बाधवारणाय विशेषणद्वयम् इत्युक्तं। तस्य आशयः कः, तुच्छस्य ब्रह्मणश्च यदि पक्षे प्रवेशः स्यात् तत्र मिथ्यात्वरूपं साध्यं नास्ति इति कृत्वा बाधो भवति इति आशयः। यथा साध्यं नास्ति तथा हेतुरपि नास्ति खलु। तुच्छस्य पक्षे प्रवेशः यदि भवति, तुच्छे दृश्यत्वरूपो हेतुरस्ति वा नास्ति, जडत्वमस्ति वा नास्ति, परिच्छिन्नत्वमस्ति वा नास्ति, तर्हि यः कश्चन हेतुः पश्चात् वक्ष्यते सः हेतुः तत्र तुच्छे नास्ति, ब्रह्मणि च नास्ति। यथा ब्रह्मणि न भवति तथा दृश्यत्वं परिष्कर्तव्यं, तुच्छेपि यथा न भवति तथा दृश्यत्वं परिष्कर्तव्यमेव। एवञ्च स्वरूपासिद्धिवारणाय इत्यपि वक्तुम् उचितम्। तुच्छे ब्रह्मणि च बाधवारणाय इति सम्यगेव, स्वरूपासिद्धिवारणाय इति कुतो नोक्तम्। स्वरूपासिद्धिवारणाय इत्यपि वक्तव्यम् आसीत् खलु, कुतो नोक्तम् इति कश्चन विचारः। तत्र उक्तम्, इदानीं विप्रतिपत्तिवाक्यस्य खलु वयं विचारं कुर्मः। विप्रतिपत्तिवाक्ये साक्षात् हेतुस्वरूपपर्यालोचनया ये दोषाः वक्तव्याः, हेत्वाभासाः वक्तव्याः, ते न वक्तुं शक्याः, यतोहि हेतुः एतावता नोपस्थितः।
हेतुः कः वक्ष्यते इति न ज्ञायते खलु। साध्यं तु उपस्थितं विप्रतिपत्तिवाक्यदशायां साध्यम् उपस्थितमेव अस्ति। एवञ्च साध्यम् आदाय ये दोषाः चिन्तयितुं शक्यन्ते ते एव इदानीं चिन्तनीयाः। बाधस्तु साध्यस्वरूपं दृष्टं चेत् बाधः अस्ति न वा इति अस्माभिः चिन्तयितुं शक्यते। हेतुः वक्ष्यते एतावता नोक्तं खलु। तस्मात् विप्रतिपत्तिदोषत्वेन स्वरूपासिद्धिः व्यभिचारः इत्यादिकं नैव वक्तव्यम् इति कृत्वा ग्रन्थकारः मूलकारः स्वरूपासिद्धिवारणाय च इति नोक्तवान् इति समाधानं दत्तं। तदा सिद्धान्ती पृच्छति, सिद्धान्ती इति न कश्चित् पृच्छति, भोः तत्र बाधः बाधोऽपि तर्हि नोद्भावनीयः। किमर्थम् इत्युक्ते बाधोऽपि हेत्वाभासः खलु। यद्यपि हेतुस्वरूपपर्यालोचनं विनापि बाधः चिन्तयितुं शक्यते सत्यं, परन्तु बाधोऽपि हेत्वाभासः इत्येव खलु व्यवहारः। हेतोरेव दोषः, हेतुदोषत्वं यथा स्यात् तथा अस्माभिः व्यवहर्तव्यमेव। परम्परासम्बन्धमादाय हेतुदोषत्वं वक्तव्यं सर्वस्यापि। तर्हि हेतुदोषः कोऽपि नोद्भावनीयः विप्रतिपत्तिवाक्ये इत्येव भवता आर्जवेन वक्तव्यं। कोऽपि हेतुदोषो न वक्तव्यः। हेतुदोषाः सर्वे हेत्वाभासाः। तत् हेतोरुपस्थित्यनन्तरमेव बाधोऽपि तदनन्तरमेव वक्तव्यः। परन्तु बाधः उच्यते विप्रतिपत्तिवाक्यकाले। तत् केनाभिप्रायेण इत्युक्ते विप्रतिपत्तिवाक्ये वस्तुगत्या विप्रतिपत्तिवाक्यं नाम अनुमानप्रयोगो न। विप्रतिपत्तिवाक्ये हेत्वाभासः आलोच्यते इति कथं? तदेव असङ्गतमस्ति। लक्षणनिरूपणकाले व्यभिचारः इत्युक्ते कथं भवति? परन्तु उच्यते खलु। यदि एवं मिथ्यात्वं परिष्क्रियते तर्हि व्यभिचारो भवति। तत् केनाभिप्रायेण इत्युक्ते अनुमाने यदा प्रवेशनं क्रियते तदा व्यभिचारो भवति इत्यर्थः। मिथ्यात्वस्य लक्षणं साध्यस्य लक्षणं किमर्थं चिन्त्यते? इदमेव लक्षणं लक्षणेन लक्षितं यत् मिथ्यात्वं तद अनुमाने साध्यं भविष्यति। तस्यां दशायां सिद्धसाधनं वा अर्थान्तरं वा यत्किञ्चित् भविष्यति तद् लक्षणनिरूपणकालेऽपि चिन्त्यते। तद्वत् तेनैव न्यायेन विप्रतिपत्तिवाक्यनिरूपणकाले कथं हेत्वाभासविचारः क्रियते इत्युक्ते विप्रतिपत्तिवाक्ये यः पक्षः, पक्षः इत्येव न वक्तव्यं, या प्रतिज्ञा, एत विप्रतिपत्तिवाक्ये यः धर्मी इति वक्तव्यं। पक्षः इति व्यवहारः एव न उचितः विप्रतिपत्तिवाक्ये। यः धर्मी, यच्च तत्र धर्मः निर्दिश्यते तदेव इतः परम् अनुमाने प्रतिज्ञायां घटकी भवति। अनुमाने परार्थानुमाने प्रथमतः यदा प्रतिज्ञा क्रियते तर्हि अद्वैतिना कथं प्रतिज्ञा कर्तव्या? ब्रह्म प्रमादरिक्ता बाध्यत्वे सतिसत्त्वेन प्रतीत्यर्हं चिद्भिन्नं प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगी इति प्रतिज्ञा। दृश्यत्वं हेतुः एवं वक्तव्यं। यत्र यत्र दृश्यत्वं तत्र प्रतिपन्नोपाधौ त्रैकालिकनिषेधप्रतियोगित्वं यथा शुक्तिरूप्यम् एवं रूपेण अवयवाः प्रदर्शनीयाः। एवञ्च विप्रतिपत्तिवाक्यकाले यद् उपस्थितं तदेव पश्चात् अनुमाने प्रतिज्ञायामपि निवेशं लभते इत्यभिप्रेत्य खलु अत्र इदं बाधोऽपि उद्भाव्यते। तर्हि तुल्यन्यायेन अग्रे यद् अनुमानप्रयोगो भविष्यति, भविष्यन्तम् अनुमानप्रयोगम् अनुसन्धाय स्वरूपासिद्धिरपि उद्भाव्यतां। को दोषः इति इत्यादि विचाराः कृताः। इतोपि अग्रे अनेकाः शङ्काः तत्र कृताः। यतोहि सत्यं तथापि इयान् भेदः अस्ति। साध्यम् उपस्थितं हेतुः नोपस्थितः। यदि कश्चित् अग्रे हेतुं वदिष्यति, अद्वैती हेतुं वदिष्यति, सः हेतुः समीचीनं हेतुं खलु वदिष्यति। समीचीनं हेतुं यदा वदिष्यति तर्हि पक्षे यदा सः वर्तते तर्हि ब्रह्मणोऽपि पक्षे प्रवेशः यदि स्यात् तर्हि दृश्यत्वरूपो हेतुः ब्रह्मणि नास्ति इति कृत्वा स्वरूपासिद्धिः वक्तुं शक्यते इति। तथा न
हेतोः अनुपस्थितिदशायां स्वरूपासिद्धिः न वक्तुं शक्यते। यतोहि यदि अद्वैती निपुणः स्यात् तर्हि खलु समीचीनं हेतुं वदिष्यति। यदि सः असमीचीनं हेतुं वदिष्यति इत्युक्ते ब्रह्म तुच्छसाधारणम् एकं धर्मं हेतुत्वेन उद्भावयेत् तर्हि स्वरूपासिद्धिरस्ति वा? नास्ति। ब्रह्म तुच्छसाधारणं हेतुं यदि वदेत् सः अनिपुणः, अनिपुणश्चेत् सः यदि निपुणश्चेत् ब्रह्म तुच्छ व्यावृत्तं हेतुं वदिष्यति। व्यभिचारादिकं पर्यालोच्य ब्रह्म तुच्छ व्यावृत्तं हेतुं वदिष्यति। को वा जानाति? यदि अनिपुणः स्यात् तर्हि ब्रह्मणि तुच्छे च व्यभिचारम् अनालोचयन् कञ्चित् धर्मं हेतुत्वेन निर्दिशेत् तर्हि सः धर्मः ब्रह्मणि तुच्छे च भवति चेत् स्वरूपासिद्धिः प्रष्टुं न शक्यते। तस्मात् स्वरूपासिद्धिर्नोद्भावनीयः इति। तदुपरि उक्तं भोः वादिप्रतिवादिनौ परीक्षणीयौ इत्यस्ति। एवञ्च निपुण एव सः भवितुमर्हति, कथम् अनिपुणस्य प्रवेशः इति चेत् तथा न वक्तुं न शक्यते। यतोहि परीक्षया कियत् निर्णेतुं शक्यते? आभिमानिकनिश्चयाभिप्रायं। निश्चितौ हि वादं कुरुतः इति तु आभिमानिकनिश्चयाभिप्रायम् इत्यस्ति। एवञ्च एतत् सर्वं वक्तुं न शक्यते इति अतः स्वरूपासिद्धेः उद्भावनं न कृतम् इत्युक्तम्। एतावत्पर्यन्तम् उक्त्वा वस्तुतस्तु स्वरूपासिद्धेः उद्भावने दोषो नास्ति। हेत्वाभासाः उद्भावयितुं शक्यन्ते। पश्चात् यदि समीचीनं हेतुं सः वदेत् तर्हि अत्र स्वरूपासिद्धिः भविष्यति इत्यभिप्रायेण स्वरूपासिद्धेरपि उद्भावने दोषो नास्ति इत्येव वक्तव्यम् इति वस्तुतस्तु पक्षः इति उक्तं। बाधपदं स्वरूपासिद्धेरपि उपलक्षणम् इत्येव। ब्रह्मणि तुच्छे च बाधवारणाय दलं निवेशनीयम् इति यदुक्तं तत् स्वरूपासिद्धिवारणाय इत्यपि तत्र विवक्षितमेव इत्युक्तम्। प्रयोज्य न्यायप्रयोगकालीनस्य न्यायप्रयोगसम्बन्धिनः दोषस्यापि दोषत्वं उपचारेण स्वीकृत्य खलु इदानीम् उच्यते। अन्यथा विप्रतिपत्तिदोषः इति हेत्वाभासः कथम् उच्यते? एवञ्च तत् प्रकल्प्य उच्यते इति स्थिते तत्र दोषो नास्ति। स्वरूपासिद्धि वारणाय इत्यपि युज्यते एव। ग्रन्थकृताञ्च तत् इष्टमेव इत्यपि तत् कथं ज्ञायते इत्युक्ते अत एव ग्रन्थकारः संदिग्धानैकान्तिकता इति अत एव न संदिग्धानैकान्तिकता इति वदति। अनैकान्तिकता नाम कः? व्यभिचारः, संदिग्धव्यभिचारः इत्यर्थः। व्यभिचारस्तु कदा वक्तव्यः? वस्तुगत्या हेतु उपस्थित्य अनन्तरमेव खलु व्यभिचारः चिन्तयितुं शक्यते। परन्तु ग्रन्थकारस्तु मूलकारः सिद्धिकारः व्यभिचारं चिन्तयति। विप्रतिपत्तिवाक्यविचारकाले व्यभिचारविचारं करोति खलु। व्यभिचारविचारं केनाभिप्रायेण करोति सः इत्युक्ते अग्रे वक्ष्यमाणं हेतुं पर्यालोच्य इदानीं व्यभिचारविचारम् उपस्थापयति। अत एव संदिग्धानैकान्तिकता नास्ति इत्यादि कथनेन मूलकारः हेतुदोषाणाम् इत्युक्ते अग्रे वक्ष्यमाणस्य हेतोः दूषणमपि विप्रतिपत्तिदूषणत्वेन चिन्तयितुं योग्यम् इति मन्यते इति ज्ञायते। तथा च विप्रतिपत्ति काले हेतुदोषाणाम् उपस्थापने दोषो नास्ति इत्येवं स्वरूपासिद्धिवारणाय इत्यपि वक्तुम् उचितम् इति पर्यवसानं कृतं तस्य विचारस्य। अयम् एकः विचारः। इतः परं प्रसङ्गात् पुनः सत्तादात्म्यम् इति दलम् आदाय इव कश्चन अवान्तरविचारः कृतः। अयं च साक्षात् मूलसम्बन्धी विचारो न, अवान्तरविचारः अवश्यम् अत्र अद्वैतिभिः ज्ञातव्यः इति कृत्वा तादात्म्यविचारः कश्चन कृतः। तादात्म्याध्यासविषये महान् विचारः कृतः। वस्तुगत्या स्वल्पो विचारो न, महान् विचारः तत्र प्रसङ्गात् कृतः। तत्किञ्चित् उपस्थापयामि यथा समयः समाप्तश्चेत् सः
एतावता सः विचारः मया त्यज्यते। अनन्तरं श्वः प्रथममिथ्यात्वसम्बन्धिनं विचारं करिष्यामः। एवमस्ति, इदं पदार्थे रजतस्य तादात्म्यम् इव सद्रूपे ब्रह्मणि दृश्यसामान्यस्य तादात्म्यम् उत्पद्यते इति वक्तव्यं। सन्घटः इत्यादि प्रतीतेर्विषयः इति वक्तव्यम्। इदं पदार्थे यथा रजतस्य तादात्म्यं तथा सद्रूपे ब्रह्मणि दृश्यसामान्यस्य तादात्म्याध्यासः वक्तव्यः। तेनैव सन्घटः इत्यादि प्रतीतिः निर्वोढुं शक्यते इति भवता उच्यते। तर्हि घटादिदृश्ये सद्रूप ब्रह्म तादात्म्यमपि अध्यस्तम् इति वक्तव्यं। घटादिदृश्ये सद्रूप ब्रह्म तादात्म्यमपि अध्यस्तं। ब्रह्मणि घटादि तादात्म्यम् अध्यस्तं, घटे सद्रूप ब्रह्म तादात्म्यमपि अध्यस्तं। परस्परं तादात्म्यद्वयं मध्यस्थम् इति वक्तव्यं न वा इति। अवश्यं वक्तव्यमेव इति सिद्धान्तिना अङ्गीक्रियते। इदानीं किमर्थमयं प्रश्नः प्रसङ्गात् आगतः इत्युक्ते, दृश्यं खलु पक्षः। दृश्यं नाम विमतं जगत् पक्षः। विमते जगति सत्तादात्म्यमस्ति इति स्वीकृत्य खलु द्वितीयं दलं योजयितुं शक्यते। तर्हि कोऽर्थः? सद्रूपे ब्रह्मणि घटादि तादात्म्यम् अस्ति इत्युक्ते तादात्म्याध्यासो अस्ति वर्तते इति यथा स्वीक्रियते, तथा घटे सद्रूप ब्रह्म तादात्म्यमपि अस्ति इति वक्तव्यम्। एतत् सर्वम् अध्यासं विना न वक्तुं शक्यते। तथा च परस्परं तादात्म्याध्यासो वक्तव्यः। इदं किम् अत्र अस्माकं नूतनं किमपि नास्ति, इतरेतराध्यासः इत्येव भाष्यकारैरुक्तं। परस्पराध्यास एव, यत्र यत्र अध्यासः तत्र परस्परमेव अध्यासः। एतद्गतो धर्मः तत्र तद्गतो धर्मः एतस्मिंश्च अध्यस्यते इत्येव। अत्र अस्माकं किमपि नूतनं नास्ति अत्र, परन्तु पूर्वपक्षी एवं चोदयति, एवं भवता किम् उभयमपि परस्परम् अध्यासः इति स्वीक्रियते वा इति। यदि स्वीक्रियते तर्हि तत्र मानं नास्ति इति पृच्छति। तत्र उच्यते तथा न। दृष्टान्ते अपि इदं रजतमिदम् इति प्रतीतिद्वयनिर्वाहाय तादात्म्यद्वयम् अङ्गीकर्तव्यमेव इति। इदं रजतमिदम् इति प्रतीतिद्वयमेव तत्र मानम् इत्युक्त्वा दृष्टान्ते प्रथमतः तादात्म्यद्वयम् अङ्गीक्रियते। इत्युक्ते इदं तादात्म्यं रजते, रजततादात्म्यम् इदमि भासते। तथा च इदं तादात्म्यद्वयम् अनियोगि प्रतियोगि भेदेन। रजते इदं तादात्म्यं नाम रजतानियोगिक इदं पदार्थ प्रतियोगिक तादात्म्यम्, इदमि रजततादात्म्यं नाम इदं पदार्थानियोगिक रजत प्रतियोगिक तादात्म्यम् इति इदं तादात्म्यद्वयम्। एतत् तादात्म्यद्वयं तत्र इदं रजतमिति प्रातिभासिकभ्रमस्थले उत्पद्यते इति स्वीकर्तव्यम्। इदं तादात्म्यद्वयम् इत्यपि स्वीकर्तव्यम्। तत् सर्वम् इदानीं समर्थ्यते। किमर्थं तादात्म्यद्वयमिति स्वीकर्तव्यम् इत्युक्ते अनुयोगिप्रतियोगिभेदेन। अनुयोगिप्रतियोगिभेदेन इदं तादात्म्यद्वयम् उत्पद्यते इति यदि न स्वीक्रियेत तर्हि इदं रजतमिदम् इति प्रतीतिद्वयम् उपपादयितुं न शक्येत। अतः तत्र तादात्म्यद्वयम् उत्पद्यते इति स्वीक्रियते। तुल्यन्यायेन सद्रूपे ब्रह्मणि घटतादात्म्यम् उत्पद्यते, घटे च सत्तादात्म्यम् उत्पद्यते, सद्रूप ब्रह्मतादात्म्यम् उत्पद्यते इति तादात्म्यद्वयोत्पत्तौ प्रमाणमस्ति इति दृष्टान्ते संसाध्य अनन्तरम् अत्रापि अस्ति इति समर्थनाय महान् विचारः कृतः। तदेव उच्यते दृष्टान्तेपि इदं रजतमिदम् इति प्रतीतिद्वयनिर्वाहाय इदं प्रतियोगिकतादात्म्यस्य रजते, रजतप्रतियोगिकतादात्म्यस्य च इदमि यथा अध्यासः तथा दार्ष्टान्तिकेपि परस्पराध्यासानुभवादिकमेव
उभयविधाध्यासे प्रमाणं परस्पराध्यासानुभवः इदं रजतं रजतमिदं इतिवत् सन् घटः घटः सन् इत्येव उच्यतां तावदेव विशेषणविशेष्यभावव्यत्यासेन प्रतीतिद्वयं प्रमाणत्वेन स्वीक्रियते इति। तत्र पूर्वपक्षी एतावता श्रुत्वा गच्छति इति न, सः पृच्छति दृष्टान्तेऽपि एकेनैव अध्यासेन प्रतीतिद्वयनिर्वाहः भवति खलु, एकमेव सत्तादात्म्यम् उत्पद्यताम्, तत्र सत्तादात्म्यद्वयम् इति किमर्थम्? इदं प्रतियोग सत्तादात्म्यमिति न, इदं रजततादात्म्यम्, इदमी रजततादात्म्यं रजते इदं तादात्म्यम् इति तादात्म्यद्वयस्य उत्पत्ति किमर्थम्? एकेनैव तादात्म्येन प्रतीतिद्वयं किमर्थं निर्वोढुं न शक्यते इति तत्र उच्यते तथा न। इदं रजतमित्यादि भ्रमस्थले इदं रजतं जानामि रजतम् इदं जानामि इति आकारद्वय अनुव्यवसायात्मकः अनुभवः वर्तते। तत्र आद्ये इदं विषयतावच्छिन्ना रजततादात्म्यविषयता, द्वितीये रजतविषयतावच्छिन्ना इदं तादात्म्यविषयता च चिद्रूप अनुभवनिष्ठा भाति इत्येवं रूपेण महान् विचारः प्रस्तूयते। तत्र अत्र अन्तः प्रविश्य वक्तव्यं चेत् बहु वक्तव्यं, तत्र तात्पर्यमात्रं वदामि। द्वयोः विषयतयोः अवच्छेद्यावच्छेदकभावः व्यवह्रियते। इदं किञ्चित् विलक्षणमस्ति। विषयतयोः निरूप्यनिरूपकभाव एव सामान्यतः शास्त्रेषु उच्यते। विषयतयोः इदं विषयता इदमी अस्ति, रजतविषयता रजते अस्ति, तयोर्विषयतयोः रजतविषयता निरूपिता इदं विषयता इत्येव उच्यते। ययोर्विषयतयोः निरूप्यनिरूपकभावः तन्निरूपितविषयितयोः ज्ञाननिष्ठयोः अवच्छेद्यावच्छेदकभावः। विषयिताद्वयं ज्ञाने अस्ति, एवं खलु, एकस्मिन् ज्ञाने रजतनिष्ठविषयता निरूपिता विषयिताप्यस्ति, इदं निष्ठविषयता निरूपितविषयिताप्यस्ति, तयोर्विषयितयोः एकत्र ज्ञाने विद्यमानयोरवच्छेद्यावच्छेदकभावः इति प्रसिद्धो व्यवहारः तर्कशास्त्रे अस्ति। इदं किञ्चित् विलक्षणमस्ति। अत्र विषयतयोरेव अवच्छेद्यावच्छेदकभावः इति स्वीकृत्य व्यवहारः कृतः। अयं च व्यवहारः किं मूलः इति वक्तव्यं चेत् किञ्चित् तत्र दुरूहमस्ति। दुरूहं नाम तत् अत्र यत्नेन निरूपणीयमस्ति, तत्र न प्रविशामि। ग्रन्थाध्ययन ब्रह्मानन्दीय अध्ययनकाले एव तत् स्पष्टीभविष्यति। अस्तु, एवं व्यवहारः कृतः इति एतावन्मात्रम् इदानीं चिन्तयन्तु। तत्र प्रकृते अपेक्षितांशस्तु एतावानेव। इदं रजतं जानामि इत्यस्ति किल, इदं विषयता ज्ञाननिरूपिता, इदं विषयता नाम इदन्निष्ठविषयता इत्यर्थः। इदं पदार्थनिष्ठविषयता, इदं विषयता इति लाघवेन व्यवह्रियते। इदं विषयता अस्ति, रजतविषयता च अस्ति, तयोर्विषयतयोः अवच्छेद्यावच्छेदकभावः इति इदानीम् उक्तरीत्या व्यवहारः ज्ञातव्यः। तत्र एवञ्च इदं विषयतावच्छिन्ना रजततादात्म्यविषयता, रजतविषयता इति नोक्तं, रजततादात्म्यविषयता इत्युक्तं। साक्षात् तादात्म्यविषयता अवच्छेद्या भवति, इदं विषयता अवच्छेदिका भवति। इदं विषयता अवच्छेदिका विषयता, रजततादात्म्यविषयता अवच्छेद्या विषयता। एवञ्च इदं विषयतावच्छिन्ना रजततादात्म्यविषयता प्रतीयते। द्वितीये ज्ञाने रजतमिदं जानामि इत्यत्र रजतविषयतावच्छिन्ना इदं तादात्म्यविषयता प्रतीयते। इदं च चिद्रूप अनुभवनिष्ठा भाति इत्युक्तं। चिद्रूप अनुभवे एतद्वयं प्रतीयते इति। तद् वस्तुगत्या किं कृतं, वृक्षे कपिसंयोगः तदभावः इति वदानीतमस्ति। वृक्षस्थाने चिद्रूप अनुभवः, तत्रत्य अवच्छेद्यावच्छेदकभावः यथा तथैव अत्रापि कल्प्यते इत्यादिकम् अग्रे वक्ष्यमाणमस्ति। अयं किञ्चित् महान् दीर्घविचारः। अयं संक्षेपेणापि न बोधयितुं शक्यते इत्येव स्थितिः। किमर्थम् आरब्धमित्येव न जानामि, परन्तु एवं कश्चन विचारः अस्ति इति जानन्तु तावदेव। ब्रह्मानन्दीये एव क्रमेण पङ्क्तिशः पठनीयं, तदा एव किम् उच्यते इति अवगन्तुं शक्यते। एवञ्च अस्तु, एतावता इदं सारं जानन्तु।
अवच्छेद्यावच्छेदकभावद्वयम् आदायैव प्रतीतिद्वयम् इदानीं निर्वोढव्यमस्ति। तदर्थं प्रत्येकमेव तादात्म्यद्वयम् उत्पद्यते इति स्वीकर्तव्यम्। यतोहि किमुक्तं पूर्वम् इदं रजतं जानामि इत्यत्र इदं विषयताया अवच्छिन्ना विषयता भवति रजततादात्म्यविषयता। रजतमिदं जानामि इत्यत्र रजतविषयतया अवच्छिन्ना विषयता भवति इदं तादात्म्यविषयता। इदं तादात्म्यविषयता एकत्र अवच्छिन्ना, अन्यत्र रजततादात्म्यविषयता अवच्छिन्ना। तर्हि द्वयोर्विषयतयोः आश्रयीभूतं तादात्म्यं द्वयमेव भवेत्। एकम् आदाय निर्वोढुं न शक्यते। तस्मात् तादात्म्यद्वयोत्पत्तिः स्वीकर्तव्या इत्यत्रैव तात्पर्यम्। तदुपरि पृष्टम् एवमपि तादात्म्यद्वयम् उत्पद्यते इति कथम् अवगन्तव्यम् इति उच्यते। इदं रजतम् इदम् इति यत् सम्भावितं ज्ञानद्वयं तत् बाधकप्रत्ययेन मिथ्या इति निश्चितम्। एतत् तादात्म्यद्वयमपि मिथ्यैव। तत्र भ्रमस्य इत्युक्ते वृत्तेः भ्रमस्थलीयवृत्तेः मिथ्यात्वं कथं वक्तव्यम् इत्युक्ते विषयविशिष्टरूपेण एव वक्तव्यम्। विषयस्य मिथ्यात्वं विना तत् मिथ्या इति वक्तुं न शक्यते, बाध्यते इति वक्तुं न शक्यते। विषयस्य बाधितत्वम् अवश्यं वक्तव्यम्। बाधितविषयकज्ञानं खलु भ्रमः। तस्मात् अवश्यं विषयस्य बाधं विना विषयविशिष्टरूपेण भ्रमस्यापि बाधो वक्तुं न शक्यते। भ्रमस्य बाधो वक्तव्यः इत्युक्ते विषयविशिष्टरूपेण एव वक्तव्यं। तद्वक्तुं विषयस्य बाधः अवश्यं वक्तव्यः। समीचीनं। तथा च विषयविशिष्टत्वेन रूपेणैव भ्रमस्य मिथ्यात्वम् इत्यतः विषयस्यापि बाधकति बाध्यत्वम् अवश्यं वक्तव्यम् इति सर्वैः अङ्गीक्रियते। सर्वैः न, विशिष्य अद्वैतशास्त्रे इदं निरूप्यते। तत्र इदं पदार्थस्य बाधः वक्तुं शक्यते वा? इदं पदार्थस्य अबाधितया स्वरूपेण सत्यत्वावगमात् व्यावहारिकत्वमेव वक्तव्यम् इत्यतः मिथ्यात्वेन निश्चीयमान रजततादात्म्योपहितरूपेण मिथ्यात्वं वक्तव्यम्। भ्रमे भासमानस्य सर्वस्यापि मिथ्यात्वं वक्तव्यम् इति कश्चन विषयः निरूप्यते तैः। किम् इदं पदार्थस्यापि मिथ्यात्वं वक्तव्यं सत्यम् इति। तत् कथं भोः? इदं पदार्थः व्यावहारिकः खलु। सत्यं, यद्यपि स्वरूपेण व्यावहारिकः, इदं पदार्थः स्वरूपेण मिथ्या इति न, परन्तु बाधकप्रत्ययस्य विषयः खलु सः। तर्हि इयं प्रतिज्ञा क्रियते अद्वैतिना, बाधकप्रत्ययस्य यो विषयः स सर्वोऽपि केनापि रूपेण बाध्यः इति वक्तव्यम्। इदं पदार्थोऽपि केनचित् रूपेण बाध्य एव इति अवश्यं वक्तव्यम्। इदं पदार्थस्य स्वरूपेण बाधो यद्यपि नास्ति, तथापि मिथ्यात्वेन निश्चीयमान रजततादात्म्यविशिष्टरूपेण इदं पदार्थः मिथ्यात्वेन निश्चीयमान रजततादात्म्यविशिष्टरूपेण इदं पदार्थोऽपि मिथ्या इति व्यवहारः इष्टः। मिथ्यात्वं वक्तव्यम्। रजत तत्तादात्म्ययोस्तु स्वरूपेणैव मिथ्यात्वम् इति विशेषः। तत्र बाध्यमानेषु पदार्थेषु रजतं बाध्यते, रजततादात्म्यं बाध्यते, तद्वयमपि स्वरूपेणैव उत्पन्नं बाध्यते च, क्लेशः एव नास्ति, मिथ्यात्वं भवति। एवञ्च एवं स्थिते अत्र पञ्चकम् उत्पद्यते। केषाम् उत्पत्तिः वक्तव्या इत्युक्ते प्रातिभासिकभ्रमस्थले पञ्चानाम् उत्पत्तिर्वक्तव्या इति विशिष्य ब्रह्मानन्दीये समर्थितम्। इदं तु मनसि धर्तव्यम् इत्येतदर्थम् उक्तम्। अन्ये विचाराः अग्रे गच्छन्तु नाम इदमि रजततादात्म्यम् उत्पद्यते। तत् किमर्थम् उत्पद्यते इति वक्तव्यम् इत्युक्ते तादृशतादात्म्यविशिष्टरूपेणैव इदं पदार्थस्य मिथ्यात्वं वक्तव्यम्। तदर्थं तदुत्पद्यते इति वक्तव्यम्। इदमि रजततादात्म्यम् उत्पद्यते। अन्यथा इदं रजतम् इति तादात्म्येन प्रतीतिर्न स्यात् खलु। इदमि रजततादात्म्यम् उत्पद्यते, रजतम् उत्पद्यते, रजतत्वसंसर्गः इदमि उत्पद्यते, इदमि त्रयम् उत्पद्यते। रजतं, रजततादात्म्यं,
रजतत्व तादात्म्यं, रजतत्व संसर्गो नाम रजतत्व तादात्म्यमेव। एतत्त्रयम् इदमि उत्पद्यते। इदमि इति केवलं लौकिकव्यवहारः, इदमवच्छेदेन चैतन्ये इत्यर्थः। इदमवच्छेदेन चैतन्ये उत्पद्यते इत्यर्थः। एवमेव रजते अपि द्वयम् उत्पद्यते। रजते किं द्वयम् उत्पद्यते? इदं तादात्म्यम्, इदं त्वसंसर्गश्च। किमर्थं? रजतम् इदम् इति प्रतीतिरस्ति खलु। तर्हि इदं त्वसंसर्गोऽपि अपेक्षते, इदं तादात्म्यं च अपेक्षते। एवञ्च रजते द्वयम्, इदं तादात्म्यम्, इदं त्वसंसर्गः। इदमि त्रयम्, रजतं रजततादात्म्यं, रजतत्वसंसर्गश्च। वस्तुगत्या षण्णाम् उत्पत्तिः वक्तव्या आसीत्, एकं न्यूनं जातं। किमर्थम् एकं न्यूनं जातम् इत्युक्ते रजते द्वयमेव उत्पद्यते, रजते इदं नोत्पद्यते। इदं पदार्थस्य स्वरूपेण उत्पत्तिर्नास्ति खलु। इदमि रजतम् उत्पद्यते इत्युक्तं, तत् स्थाने किं वक्तव्यमासीत्? रजते इदम् उत्पद्यते इति वक्तव्यमासीत्। तन्नास्ति, इदं पदार्थः पूर्वमेव उत्पन्नः, तत्र अस्ति, तात्कालिकः न सः इति कृत्वा एकं न्यूनं जातम्। अतः पञ्चकम् उत्पद्यते इति समर्थितम्। तत्र एतावतापि अयं विषयः सर्वोऽपि मनसि धर्तव्यः। अस्तु, एतावतापि तस्य किम् उत्तरम् आगतं? तत्र प्रतीतिद्वयनिर्वाहाय तादात्म्यद्वयम् उत्पद्यते इति सम्यक् समर्थितं वा इत्युक्ते तस्य समर्थनम् एवं कर्तव्यं। तत्र मूलं किं? तस्य तादात्म्यद्वयोत्पत्तेः आवश्यकता कुतः का इत्युक्ते, यदि एकमेव तादात्म्यं प्रतीतिद्वयनिर्वाहकम् इत्युच्येत तत् शास्त्रविरुद्धम्। एकेन तादात्म्येन प्रतीतिद्वयनिर्वाहो न वक्तव्यः। ज्ञानयोः आकारभेदः न स्यात् इति। एकमेव तादात्म्यं चेत् ज्ञानयोः आकारभेदो न स्यात्। ज्ञानयोः मिथः वैलक्षण्यं, परस्परं वैलक्षण्यं किं कृतम् इति पृष्टे आकारभेदेन वक्तव्यं। ज्ञानस्य आकारभेदः किं कृतः? विषयभेदकृतः। अर्थेनैव विशेषो हि निराकारतया धियाम् इति उदयनाचार्यैः उक्तम्। निराकारतया धियाम् इत्युक्ते बौद्धैः यथा ज्ञानमेव घटः इति उच्यते तथा न इति। ज्ञानस्य स्वान्तर्गतः कश्चन आकारो नास्ति। ज्ञानस्य आकारो नाम ज्ञानस्य आकारः उच्यताम् इत्युक्ते किं? ज्ञाने भासमानाः विषयाः खलु उच्यन्ते अस्माभिः। ब्रह्मज्ञानस्य आकारः उच्यताम्, वयं किं वद इदं रजतम् इति। ज्ञानस्य आकारः उच्यताम् इत्युक्ते अस्माभिः विषयः उच्यते, एवं खलु। इदं रजतम् इति ज्ञानस्य आकारः, अयं घटः इति ज्ञानस्य आकारः। अनेन किं ज्ञायते? ज्ञानस्य आकारो नाम ज्ञानस्य स्वरूपे विद्यमानं किमपि न। बौद्धैः उच्यमानवत् तथा न वक्तव्यं। बौद्धाः किं वदन्ति? विज्ञानवादिनः घटः पटः इत्येतत् सर्वं ज्ञानस्यैव स्वरूपमिति, ज्ञानमेव विषयरूपेण अस्ति इति वदति। ज्ञानात् बहिर्विषयो नास्ति, ज्ञानमेव घटः इति, ज्ञाने घटत्वमस्ति इति वदति। घटज्ञानं नाम किं? घटज्ञानम् इति यद् भवता उच्यते तस्मिन् ज्ञाने एव घटत्वमस्ति, ज्ञानमेव घटः इति रूपेण तेषां व्यवहारः। अयमेव साकारवादः इति उच्यते। इदं तु अन्येषां सम्मतं न। तर्हि ज्ञानस्य आकारो नाम कः? विषय एव। तस्मात् ज्ञानद्वयम् इदं ज्ञानद्वयम् इति वक्तव्यं न वा? इदं रजतं, रजतमिदम् इति ज्ञानद्वयम् इति वक्तव्यं। यदि वक्तव्यं तर्हि उभयत्रापि भासमानं तादात्म्यं भिन्नम् इति वक्तव्यं। यतः रजतं तदेव, इदमपि तदेव, किं तर्हि भिद्यते? तत्र किञ्चित् भिद्यते इति वक्तव्यं खलु। तत् ज्ञानद्वयम् इत्यपेक्षते चेत् तत्र किं भिद्यमानं किमस्ति? तादात्म्यम् इति वक्तव्यं। तस्मात् तादात्म्यद्वय उत्पत्तिः आवश्यकी इत्युक्तं। तत्र पूर्वपक्षी पृष्टवान्, विषयस्य भेदः किमर्थं कर्तव्यः? विषयतावैलक्षण्येन ज्ञानयोर्वैलक्षण्यं निरूपयितुं शक्यते इति नैयायिकस्य प्रश्नः।
विषयवैलक्षण्यं नापेक्षते, विषयतावैलक्षण्यमात्रं पर्याप्तम्। विषयतावैलक्षण्यं नाम विषयतावैलक्षण्येन विषयितावैलक्षण्यं भवति। ज्ञाने विषयिता विलक्षणा भवति विषयताभेदेन। एवञ्च एक एव विषयः तत्र विषयता भिन्ना। इदं रजतम् इति ज्ञाने यत् तादात्म्यं तदेव रजतमिदं इत्यस्मिन्नपि ज्ञाने तदेव तादात्म्यं, परन्तु तादात्म्ये विषयता भिन्ना। एका विषयता इदं प्रतियोगिक रजतानुयोगिक विषयता, अन्या विषयता रजत प्रतियोगिक इदमनुयोगिक विषय, किञ्चित् तत्र भेदेन विषयता भिद्यते इत्येव अस्तु इति शङ्का। तत्र उच्यते तथा न। तथा सति बहिर्विषयमात्रलोपापत्या साकारवादापत्तेः तदुक्तम् उदयनाचार्यैः अर्थेनैव विशेषो हि निराकारतया धियाम् इति। अर्थेन ज्ञानादत्यन्तभिन्नेन विषयेण विषय एव विशेषः इत्यर्थः। अर्थेनैव विशेषो नाम अर्थ एव विशेषः इत्यर्थः। तत्र बौद्धमतं किम् इति मया उक्तमेव, तच्च अनुभवविरोधात् न अङ्गीक्रियते इति स्पष्टम्। तत्र एवं विषयता नाम विषये विद्यमानः कश्चन धर्मः, सः कः धर्मः इति निर्वक्तव्यमस्ति। तत् ज्ञानचिद्रूपज्ञानतादात्म्यमेव विषयता इति अग्रे निरूपयिष्यते। बौद्धमतस्य खण्डनं कथं कर्तव्यम् इत्युक्ते, बौद्धमतस्य खण्डनाय तादात्म्यद्वयम् उत्पद्यते इति अवश्यं कल्पनीयम्। अन्यथा अर्थेनैव विशेषः इत्यस्य तात्पर्यं न निरूपितं स्यात्। यतोहि यदि अर्थात्मकं विशेषमादाय ज्ञानयोर्वैलक्षण्यं सम्पादयितुं यत्नो न क्रियते इति नावश्यकम् इति भवता उच्यते। विषयतावैलक्षण्यमात्रेण भवतु इति उच्यमाने तर्हि ज्ञानगतं धर्ममादाय एव विवेचनं क्रियताम्। विषयतावैलक्षण्येन कथं ज्ञानस्य वैलक्षण्यम् इति पृष्टे भवता वक्तव्यं विषयता निरूपिता विषयिता भिन्ना भवति इति। तर्हि भवान् किं करोति, विषयस्य वैलक्षण्यं विनापि विषयतानिरूपितविषयितायाः वैलक्षण्यमादाय ज्ञानयोर्भेदं कर्तुमिच्छति इति। तर्हि बौद्धस्य उपरि तव जयो न स्यात्। बौद्धस्य उपरि तव जयो न स्यात्। किमर्थमित्युक्ते बौद्धोऽपि तदिदमेव करोति कार्यं। बौद्धः ज्ञानगतमेव कञ्चन धर्ममादाय ज्ञानयोर्विशेषं निरूपयितुमिच्छति। भवानपि तथैव करोति इति आयातम्। विषयभेदो मास्तु, एक एव विषयः, तन्निष्ठ विषयतानिरूपितविषयिता ज्ञाने भिन्ना इत्यालोच्य ज्ञानगतमेव धर्मम् आदाय ज्ञानयोर्भेदं कर्तुमिच्छति यदि भवान्, तर्हि बौद्धस्य जयः स्यात् तदुपरि बौद्धस्य पराजयः त्वया कर्तुं न शक्येत। तस्मात् बौद्धस्य पराजयं कर्तुम् इच्छता किं कर्तव्यम् इत्युक्ते विषयवैलक्षण्यमादाय एव ज्ञानयोर्वैलक्षण्यं निरूपणीयं, न तु विषयतानिरूपितविषयिता वैलक्षण्यमादाय। स्वातन्त्र्येण विषयस्यैव स्वरूपेण वैलक्षण्यम् उक्त्वा ज्ञानयोर्भेदः कल्पनीयः इति वस्तुगत्या एतावता अस्य निरूपणं सम्यक् जातमिति न। यतः मध्ये मध्ये विद्यमानाः कोटिः परित्यज्य यदा उच्यते तदा ईषत् स्वारस्यभङ्गो भवत्येव। तथापि एवं कश्चन विचारः अस्ति इति एतावता जानन्तु। अनन्तरं का नाम विषयता इति महती परीक्षा कृता। विषयता इत्युक्ते कश्चन सखण्डो धर्मः इति निरूपितं। विषयता नैयायिकैः अखण्डधर्मः इति उच्यते। विषयता विषयिता इत्येतत् सर्वम् अखण्डधर्मः इति नैयायिकैरुच्यते। तादृश अखण्डस्य धर्मस्य कल्पने मानं नास्ति इत्युक्त्वा विषयता नाम सखण्डो धर्मः इति अत्र व्यवस्थापनाय महान् विचारः ब्रह्मानन्दीय कृतः। चित्तादात्म्यरूपा सा, चित्तादात्म्यस्यैव अवान्तरभेदाः कल्प्यन्ते, तदेव विषयतास्वरूपं भजते इति एवम् उक्त्वा यथा मूलस्य अग्रमूलयोरवच्छेदकत्वमस्ति। अग्रम् अवच्छेदकम् इत्युच्यते।
अग्रं वृक्षस्य अग्रं कपिसंयोगस्य अवच्छेदकं, मूलं कपिसंयोगाभावस्य अवच्छेदकम् इत्यादि व्यवहारः अस्ति खलु। तत्र अग्रमूलयोर्यादृशी अवच्छेदकता तादृशी एव अवच्छेदकता अत्र अस्ति इत्यादिकं प्रकल्प्य तत्सम्बन्धी महान् विचारः कृतः। सः विचारः आरभ्यते चेत् तत्र दीर्घदूरं वक्तव्यः विषयः अस्ति। मध्ये मध्ये उच्यते चेत् तत्र स्वारस्यभङ्गो भवति, अवगन्तुं न शक्यते इति कृत्वा एतादृशः कश्चन विचारः ब्रह्मानन्दीये अस्ति इत्येतावन्मात्र प्रतिपादनेन अहम् इमं विषयम् उपसंहरामि। श्वः अन्यं विषयं पश्यामः। एतावता अद्यतनपाठः परिसमाप्यते। श्रीगुरुभ्यो नमः। ओं तत्सत्। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।